बिल्वाष्टकं त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणं त्रिशाकैर्बिल्वपत्रैर्च अच्छिद्रैः कोमलैश्व शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पितम् सालग्रामेषु विप्रेषु तटाके वनकूपयो यज्ञकोटिसहस्राणाम् एकबिल्वं शिवार्पितम् दन्तकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्यप्रदानेन एकबिल्वं शिवार्पितम् एकञ्च एकञ्च च बिल्वपत्रै च कोटियज्ञफलं लघेत् महादेवै च पूजार्थम् एकबिल्वं शिवार्पितम् काशीक्षेत्रे निवासञ्च कालभैरवदर्शनम् गया प्रयागमे दृष्ट्वा एकबिल्वं शिवार्पितम् उमया सह देवेशं वाहनं नन्दिशङ्करं मुच्यते सर्वपापेभ्यो एकबिल्वं शिवार्पितम् लिङ्गाष्टकं ब्रह्ममुरारिसुरार्चितलिङ्गम् निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं देवमुनिप्रवरार्जितलिङ्गं कामदनकरुणाकरलिङ्गं रावणदर्पविनाशकलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गं सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धासुरासुरनन्दितलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम् कनकमहामणिभूषितलिङ्गं फनिपरिवेष्टितशोभितलिङ्गम् दक्षसुयज्ञविनाशनलिङ्गं तत्र नमामि सदाशिवलिङ्गं कुङ्कुमचन्दनशोभितलिङ्गं पङ्कजहारसुभोष सुशोभितलिङ्गम् सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणार्जितसेवितलिङ्गं भावैर्भक्तिर्भिरेवचलिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गं सदा सदाशिवलिङ्गं सुरगुरु सुरवरपूजितलिङ्गं सुरवनपुष्पसदार्जितलिङ्गम् परमपदं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं लिङ्गाश्चमिदं पुण्यं यः पटेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते लिङ्गाश्च पुण्यं यः पटेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते